अष्टाङ्गहृदयं सूत्रस्थानम् एकादशोऽध्यायः दोषादिविज्ञानीयः। अथातो दोषादिविज्ञानीयमध्यायं व्याख्यास्यामः इति स्माहुरात्रेयादयो महर्षयः। दोषधातुमलामूलं सदा देहस्य तञ्चलः उत्साहोच्छ्वासनिश्वासचेष्टावेगप्रवर्तनैः सम्यग्गत्या च धातूनाम् अक्षाणां पाटवेन च अनुगृह्णात्यविकृतः पित्तं पक्त्यूष्मदर्शनैः क्षुत्रुडृचिप्रभामेधा धीशौर्यतनुमार्दवैः श्लेष्मास्थिरत्वस्निग्धत्वसन्धिबन्धक्षमादिभिः प्रीणनैजीवनल्लेपः स्नेहोद्धारणपूरणे गर्भोत्पादश्च धातूनां श्रेष्ठं कर्म क्रमात् स्मृतम् अवष्टम्भः पुरीषस्य मूत्रस्य क्लेदवाहनं स्वेदस्य क्लेदविधृतिः वृद्धस्तु कुरुते निलः कार्श्यकार्ष्ण्योष्णकामत्वकम्पानाः शकृद्ग्रहान् बलनिद्रेन्द्रियभ्रंशप्रलापभ्रमदीनताः पीतविण्मूत्रनेत्रत्वक्षुत्रुड्दाहाल्पनिद्रताः पित्तं श्लेष्माग्निसदनप्रसेकालस्य गौरवं श्वैत्यशैत्यश्लथाङ्गत्वं श्वासकासातिनिद्रताः रसोऽपि श्लेष्मवत् रक्तं विसर्पप्लीहविद्रधीन् कुष्ठवातास्रपित्तास्रगुल्मोपकुशकामलाः व्यङ्गाग्निनाशसम्मोहरक्तत्वं नेत्रमूत्रताः मांसं गण्डार्बुदग्रन्थि गण्डोरुदरवृद्धिताः कण्ठादिष्वधिमांसै च तद्वन्मेदस्तथाश्रमम् अल्पेऽपि चेष्टिते श्वासं स्फिक्स्तनोदरलम्बनम् अस्त्यध्यस्थ्यधिदन्तांश्च मज्जानेत्राङ्गगौरवम् पर्वसु स्थूलमूलानि कुर्यात्कृच्छ्राण्यरूंषि च अतिस्त्रीकामतां वृद्धं शुक्रं शुक्राश्मरीमपि कुक्षावाध्मानमाटोपं गौरवं वेदनां शकृत् मूत्रन्तु बस्तिनिस्तोदं कृतेऽप्यकृतसंज्ञताम् स्वेदोतिस्वेददौर्गन्ध्यकण्डूः एवं च लक्षयेत् दूषिकादीनपि मलान् बाहुल्यगुरुतादिभिः लिङ्गं क्षीणे निलेङ्गस्य सादोल्पं भाषिते हितं संज्ञामोहस्तथा श्लेष्म वृद्ध्युक्तामयसम्भवः पित्ते मन्दोनलः शीतं प्रभाहानिः कफे भ्रमः श्लेष्माशयानां शून्यत्वं हृद्रवः श्लथसन्धिता रसे रौक्ष्यं श्रमः शोषो ग्लानिः शब्दासहिष्णुता रक्तेम्लशिशिरप्रीति शिराशैथिल्यरूक्षताः मांसेक्षग्लानिगण्डस्फिक्शुष्कता सन्धिवेदनाः मेदसि क्षीणे कट्याः प्लीह्नो वृद्धिः कृशाङ्गता अस्न्यस्थितोदः शदनन्दन्तकेशनखादिषु अस्नां मज्जनि सौशीर्यं भ्रमस्तिमिरदर्शनम् शुक्रे चिरात् प्रसिच्येत शुक्रं शोणितमेव वा तोदोत्यर्थं वृषणयोर्मेढ्रन् धूमायतीव च पुरीषे वायुरन्त्राणि सशब्दो वेष्टयन्निव कुक्षौ भ्रमति यात्यूर्ध्वं हृत्पार्श्वे पीडयन् भृशम् मूत्रेऽल्पं मूत्रयेत् कृच्छ्राद्विवर्णं सास्रमेव वा स्वेदे रोमच्युतिः स्तब्धरोमता स्फुटनं त्वचः मलानामतिसूक्ष्माणां दुर्लक्ष्यं लक्षयेत् क्षयं स्वमलायनसंशोषतोदशून्यत्वलाघवैः दोषादीनां यथास्मै च विद्याद्वृद्धिक्षयौभिषक् क्षयेण विपरीतानां गुणानां वर्धनेन च वृद्धिं मलानां संगाच्च क्षयैश्चातिविसर्गतः मलोचितत्वाद्देहस्य क्षयो वृद्धेस्तु पीडनः तत्रास्थनिस्थितो वायुः पित्तन्तु स्वेदरक्तयोः श्लेष्माशेषेषु तेनैषामाश्रयाश्रयिणां मिथः यदेकस्य तदन्यस्य वर्धनक्षपणौषधम् अस्थिमारुतयोर्नैवं
प्रायो वृद्धिर्हि तर्पणात् श्लेष्मणानुगता तस्मात् संशयस्तद्विपर्ययात् वायुनानुगतोऽस्माच्च वृद्धिक्षयसमुद्भवान् विकारान् साधयेत् शीघ्रं क्रमाल्लङ्घनबृहणैः वायोरन्यत्र तज्जांस्तु तैरेवोत्क्रमयोजितैः विशेषाद् रक्तवृद्ध्युत्थान् रक्तश्रुतिविरेचनैः मांसवृद्धिभवान् रोगान् शस्त्रक्षाराग्निकर्मभिः स्थौल्यकार्ष्योपचारेण मेदोजानस्थिसंशयात् जातान् क्षीरघृतैस्तिक्तसंयुतैर्बस्तिभिस्तथा विड्वृद्धिजानतिसारक्रियया विक्षयोद्भवान् मेषाजमध्यकुल्माष यवमाषद्वयादिभिः मूत्रवृद्धिक्षयोत्थांश्च मेहकृच्छ्रचिकित्सया व्यायामाभ्यञ्जनस्वेदमद्यैः स्वेदक्षयोद्भवान् स्वस्थानस्थस्य कायाग्नेरंशा धातुषु संश्रिताः तेषां सादातिदीप्तिभ्यां धातुवृद्धिक्षयोद्भवः पूर्वो धातुः परं कुर्याद्वृद्धः क्षीणश्च तद्विधं दोषादुष्टारसैर्धातून् दूषयन्त्युभये मलान् अधो द्वे सप्तशिरसि खानि स्वेदवहानि च मला मलायनानि स्युर्यथा स्वन्तेष्वतो गदाः ओजस्तु तेजो धातूनां शुक्रान्तानां परं स्मृतं हृदयस्थमपि व्यापि देहस्थितिनिबन्धनं स्निग्धं सोमात्मकं शुद्धमीषल्लोहितपीतकं यन्नाशे नियतन्नाशो यस्मिंस्तिष्ठति तिष्ठति निष्पद्यन्ते यतो भावा विविधा देहसंश्रयाः ओजः क्षीयेत कोपक्षुध्यानशोकश्रमादिभिः बिभेति दुर्बलो भीक्ष्णन् ध्यायति व्यथितेन्द्रियः दुःच्छायो दुर्मनारूक्षो भवेत् क्षामश्च तत्क्षये जीवनीयौषधक्षीररसाद्यास्तत्र भेषजम् ओजो वृद्धौ हि देहस्य तुष्टिपुष्टिबलोदयः यदन्नं द्वेष्टि यदपि प्रार्थयेता विरोधितु तत्तत्यजन् समश्नंश्च तौ तौ वृद्धिक्षयौ जयेत् कुर्वते हि रुचिं दोषा विपरीतसमानयोः वृद्धा क्षीणाश्च भूयिष्ठं लक्षयन्त्यबुधास्तु न यथा बलं यथा स्वै च दोषा वृद्धा वितन्वते रूपाणि जहति क्षीणाः समाः स्वं कर्म कुर्वते य एव देहस्य समाविवृद्ध्यै त एव दोषा विषमावधाय यस्मादतस्ते हितचर्ययैव क्षयाद्विवृद्धेरिव रक्षणीयाः इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायामष्टाङ्गहृदयसंहितायां सूत्रस्थाने दोषादिविज्ञानीयो नाम 11 अध्यायः।